द्वारं पतयो देवयाना अंतराद्या वा पृथिवी वियन्ते तेषामेव अस्यानिपतीति भावः तस्मै नो देवा परदत्तेन सर्वे श्रीमोहे मन्दपदनावसन्तक्षरत्पुरुषास्तु गतम् अस्तु तेषां मृदोनागमृदुशारदानां विभागये शामये स्यामः संवत्सराय परिवत्सराय संवत्सराय गुणता बृहन्नमः तेषां वेगं पुनतो यक्ष्मीयानां जीववसीताः दास्यामः भद्रां नश्रेयसुमने देवाक्षया वदे नलमदीमस्मान् तमामयोगोत्थितो आलयं जगं गोपाय तमदे स्योनः उत्सतो हेते मनसो हेते वाचो हेते ब्रह्मणो हेते व्योमाघायुरभिजासते समग्ने मेन्यामेनिन्द्रो व्योमादिक्षुषायो मनसा व्योमासा ब्रह्मणा घायुरभिजासते याग्ने त्वं